श्रीगुरुभ्यो नमः। हरिः ओम्। अथ भागीरथी गद्यं जन्माद्यस्य यतोन्मयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदयादि कवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। तत्र भगवतः साक्षात् यज्ञलिङ्गस्य विष्णोर्विक्रमतो वामपादाङ्गुष्ठनखनिर्भिन्न ऊर्ध्वाण्डकटाह विवरेण अन्तःप्रविष्टा या बाह्यजलधारा तच्चरणपङ्कजावने जन अरुणकिञ्जिल्कोपरञ्जिताखिल जगदघमलापहो स्पर्शनमाला साक्षात् भगवत्पदीत्यनुपलक्षित वचोभिः अभिधीयमाना अतिमहता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णुपदमाहुः यत्र हवा वीरव्रत औत्तानपादिः परमभागवतः अस्मत्कुलदेवताचरणारविन्दोदकमिति याम् अनुसवनमुत्कृष्यमाण भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदय विवशामीलितलोचन विगलितामल बाष्पकलया अभिव्यज्यमान रोम पुलक अधुनापि परमादरेण शिरसा बिभर्ति। ततः ऋषयस्तत्प्रभावज्ञाः का ऋषिलोके यां ननु तपसा आत्यन्तिकी सिद्धिरेतावती भगवति सर्वात्मनि वासुदेवे अनवरतभक्तियोगलाभेनैव उपलक्षितान् अर्थात्मकतयः मुक्तिमिवागतां मुमुक्षवः सुबहुमानम् एव अद्यापि जटाजूटैः उद्वहन्ति। ततो अनेकसहस्रकोटि विमानानीक संकुलदेवयानेन अवतरन्तीन्दुमण्डल माप्लाव्य ब्रह्मसदने निपतति। तत्र चतुर्धा विद्यमाना चतुर्भिर्नामभिश्चतुर्भिर्दिशम् अभिस्यन्दन्ति। नदी नदपतिमेव अभिविशति। सीता अलकनन्दा चक्षुर्भद्रा इति। सीता तु ब्रह्मसिदनात् केसराद्रिशिखरेभ्यो अधो अधः पतन्ति। गन्धमादनमूर्तिपतित्वा अन्तरेण भर्द्वाश्वं वर्ष्वं प्राच्यां दिशि क्षारसमुद्रं प्रविशति। एवं माल्यवच्छिखरान् निष्पतन्त्यनुपरतवेगां केतुमालामभिचक्षुः प्रतीच्यां दिशि सरित्पतिं प्रविशति। भद्राचेतुत्तरतो मेरुशिरसो निपतन्ति। गिरिशिखरमविताहाय अतिहाय शृङ्गवतः शृङ्गादभिधस्यन्दमाना उत्तरांस्तु कुरून् अतिक्रम्य उदीच्यां दिशि लवणार्णवं प्रविशति। तथैव अलकनन्दा दक्षिणेन तु ब्रह्मसदनात् बहूनि गिरिकूटान्यतिक्रम्य निषेध हिमकूटान्यतिभारसंहरन्ति रुटन्ति। भारतमेव वर्षं दक्षिणास्यां दिशि जलनिधिं प्रविशति। अन्ये नदाः नद्यश्च वर्षे अस्मिन् सन्ति बहुशो मेर्वादिर्गिरिदुहितरः। अत्रापि जम्बुद्वीपे भरतमेव वर्षं कर्मक्षेत्रम् अथान्यान्यष्टवर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानि भौमानि स्वर्गपदानि व्यपदिशन्ति।